ओम गणानां त्वां गणपतिं गणपतिगुं हवामहे गणपतिमिति गणपतिं हवामहे कविं कविं कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजमिति ज्येष्ठं राजं ब्रह्मणः ब्रह्मणस्पति पत आनः न शृण्वन्नोतिभिः ओतिभिः सीद साधनमिति साधनम् ॐ नमो भगवते रुद्राय ॐ नमस्ते ते रुद्र रुद्रमन्यवे मन्यव उतो उतो ते उतो इत्युतो तैषवे नमः नम इति नमः नमस्ते ते अस्तु अस्तु धन्वने धन्वने बाहुभ्याम् धन्वने बाहुभ्याम्
बाहुभ्यामुत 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 बाहुभ्यामिति बाहुभ्याम् बाहुभ्यामिति बाहुभ्याम् बाहुभ्यामिति बाहुभ्याम् उतते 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 ते नमः ते नमः ते नमः नम इति नमः नम इति नमः नम इति नमः याते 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 तयिषुः तयिषु तयिषु इषु शिवतमा ईशो शिवतमा ईशो शिवतमा शिवतमा शिवं शिवतमा शिवं शिवतमा शिवं शिवतमेति शिवतमा शिवतमेति शिवतमा शिवतमेति शिवतमा शिवं बभूव शिवं बभूव शिवं बभूव बभूवते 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 ते धनुः ते धनु ते धनु धनुरिति धनुः धनुरिति धनु धनुरिति धनु शिवा शरम्या शिवा शरव्या शिवा शरव्या शरव्याय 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 यातव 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 तव तया तव तया तव तया तया नः तयानः तयानः नो रुद्र नो रुद्र नो रुद्र रुद्रमृडय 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 मृडयेति मृडय मृडयेति मृडय मृडयेति मृडय याते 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 ते रुद्र ते रुद्र ते रुद्र रुद्रशिवा रुद्र शिवा रुद्र शिवा शिवा तनूः शिवा तनोः शिवा तनोः तनूरघोर तनोरघोरा तनोरघोरा घोरा पापकाशिनी अघोरा पापकाशिनी अघोरा पापकाशिनी अपापकाशिनीत्यपाप काशिनी अपापकाशिनी अपाप काशिनी अपापकाशिनी अपाप काशिनी तयानः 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 नस्तनुवा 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 तनुवा शन्तमया तनुवा शन्तमया तनुवा शन्तमया शन्तमया गिरिशन्त शन्तमया गिरिशन्त शन्तमया गिरिशन्त शन्तमयीति शन्तमया शन्तमये दिशं तमया शन्तमये दिशं तमया गिरिशन्ताभि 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 गिरिशन्तेति गिरिशन्त गिरिशन्तेति गिरिशन्त गिरिशन्तेति गिरिशन्त अभिचाकशीः अभिचाकशी अभिचाकशी छ
चाकशीति चाकशीः चाकशीति चाकशीः चाकशीति चाकशीः यामिषुं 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 इषुं गिरिशन्त इषुं गिरिशन्त इषुं गिरिशन्त गिरिशन्त हस्ते गिरिशन्त हस्ते गिरिशन्त हस्ते गिरिशन्तेति गिरिशन्त गिरिशन्तेति गिरिशन्त गिरिशन्तेति गिरिशन्त हस्ते बिभर्षि हस्ते बिभर्षि हस्ते बिभर्षि बिभर्ष्यस्तवे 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 अस्तव इत्यस्तवे अस्तव इत्यस्तवे अस्तव इत्यस्तवे शिवां गिरित्र शिवाङ्गिरित्र शिवाङ्गिरित्र गिरित्रतां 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 गिरित्रेति गिरित्र गिरित्रेति गिरित्र गिरित्रेति गिरित्र तां कुरु तां कुरु तां कुरु कुर्मा कुरु मा कुरु मा माहि गुंसि माहि गुंसि माहि गुंसि हिगुंसि पुरुषं हिगुंसि पुरुषं हिगुंसि पुरुषं पुरुषं जगत् पुरुषं जगत् पुरुषं जगत् जगदिति जगत् जगदिति जगत् जगदिति जगत् शिवेन वचसा शिवेन वचसा शिवेन वचसा वचसा त्वा वचसा त्वा वचसा त्वा त्वा गिरिश त्वा गिरिश त्वा गिरिश गिरिशाच्छ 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 अच्छा वदामसि अच्छा वदामसि अच्छा वदामसि वदामसीति वदामसि वदामसीति वदामसि वदामसीति वदामसि यथा नः यथा न यथा न सर्वं न सर्वं न सर्वं सर्वमित सर्वमित् सर्वमित् जगत् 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 जगदयक्ष्मं जगदयक्ष्मं जगदयक्ष्मम् अयक्ष्मगुं सुमनाः अयक्ष्मगुं सुमनाः अयक्ष्मगुं सुमनाः सुमना असत् सुमना असत् सुमना असत् सुमना इति सुमनाः सुमना इति सुमनाः सुमना इति सुमनाः असदित्यसत् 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 अद्य वोचत अद्य वोचत् अद्य वोचत् वोचदधि भक्ता अवोचदधि भक्ता अवोचदधि भक्ता अधिभक्ता प्रथमः अधिभक्ता प्रथमः अधिभक्ता प्रथमः अधिभक्तीत्यधिवक्ता अधिभक्तेत्यधिवक्ता अधिभक्तेत्यधिवक्ता प्रथमो दैव्यः प्रथमो दैव्यः प्रथमो दैव्यः दैव्यो भिषक दैव्यो भिषक दैव्यो भिषक
भिषगिति भिषक भिषगिति भिषक भिषगिति भिषक अहिगश्च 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 च सर्वान् च सर्वान् च सर्वान् सर्वान् जम्बयन् सर्वान् जम्बयन् सर्वान् जम्बयन् जम्बयन् सर्वाः जम्बयन् सर्वाः जम्बयन् सर्वाः सर्वाश्च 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 च यातु धान्यः च यातु धान्यः च यातु धान्यः यातु धान्य इति यातु धान्यः यातु धान्य इति यातु धान्यः यातु धान्य इति यातु धान्यः असौ यः असौ यः असौ यः यस्ताम्रः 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 ताम्रो अरुणः ताम्रो अरुणः ताम्रो अरुणः अरुणभूत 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 उत उत बभ्रुः उत बभ्रुः उत बभ्रुः बभ्रुसु मङ्गलः बभ्रुसु मङ्गलः बभ्रुसु मङ्गलः सुमङ्गल इति सुमङ्गलः सुमङ्गल इति सुमङ्गलः सुमङ्गल इति सुमङ्गलः ये च क्षेमां इमागुं रुद्राः इमागुं रुद्राः रुद्रा अभितः रुद्रा अभितः अभितो दिक्षु अभितो दिक्षु दिक्षु श्रिताः दिक्षु श्रुताः श्रिता सहस्रशः सहस्रशो सहस्रश इति सहस्रशः सहस्रश इति सहस्रशः सहस्रश इति सहस्रशः अवैषम् ईशा गुंहेडः एषा गुंहेडः हेडयीमहि ईमह इतीमहि असौ यः यो वसर्पति अवसर्पति नीलग्रीवः अवसर्पति नीलग्रीवः अवसर्पतीत्यव सर्पति अवसर्पतीत्यव सर्पति नीलग्रीवो विलोहितः नीलग्रीवो विलोहितः नीलग्रीव इति नीलग्रीवः नीलग्रीव इति नीलग्रीवः नीलग्रीव इति नीलग्रीवः विलोहित इति
लोहितः विलोहित इति विलोहितः विलोहित इति विलोहितः उतैनम् उदैनम् उदैनम् हीनं गोपाः येनं गोपाः येनं गोपाः गोपादृशन् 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 गोपा इति गोपाः गोपा इति गोपाः गोपा इति गोपाः अदृशन् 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 अदृशन्नुदहार्यः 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 उदहार्य इत्युदहार्यः उदार्य इत्युदहार्यः उदार्य इत्युदहार्यः उदैनम् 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 एनं विश्वा येनं विश्वा येनं विश्वा विश्वा भूतानि विश्वा भूतानि विश्वा भूतानि भूतानि सह भूतानि सह भूतानि सह सदृष्टः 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 दृष्टो मृडयाति दृष्टो मृडयाति दृष्टो मृडयाति मृडयाति नः मृडयाति नः मृडयाति नः न इति नः न इति नः न इति नः नमोऽस्तु नमो अस्तु नमो अस्तु अस्तु नीलग्रीवाय अस्तु नीलग्रीवाय अस्तु नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवायेति नीलग्रीवाय नीलग्रीवायेति नीलग्रीवाय नीलग्रीवायेति नीलग्रीवाय नीलग्रीवायेति नीलग्रीवाय नीलग्रीवायेति नीलग्रीवाय नीलग्रीवायेति नीलग्रीवाय सहस्राक्षाय मीढुषे सहस्राक्षाय मीडुषे सहस्राक्षाय मीडुषे सहस्राक्षायेति सहस्र अक्षाय सहस्राक्षायेति सहस्र अक्षाय सहस्राक्षायेति सहस्र अक्षाय मीढुष इति मीढुषे मीडुष इति मीडुषे मीडुष इति मीडुषे अथो ये अथो ये अथो ये अथो इत्यतो अथो इत्यतो अथो इत्यतो ये अस्य अस्य सत्त्वानः अस्य सत्त्वानः सत्त्वानोऽहम् अहं तेभ्यः तेभ्यो करम् अकरं नमः नमयिति नमः नमः प्रमं च
प्रमुञ्च प्रमुञ्च मुञ्च धन्वनः मुञ्च धन्वनः मुञ्च धन्वनः धन्वनस्त्वं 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 त्वमुभयोः त्वमुभयोः उभयोरार्त्नियोः उभयोरार्त्नियोः आर्त्नियोर्ज्याम् ज्यामिथिज्याम् याश्च चते छते ते हस्ते हस्तयिषवः हस्तयिषवः इषवः परा ईशवः परा पराताः परादा ता भगवः भगवो वप भगव इति भगवः वपेति वप अवतत्य धनुः अवतत्येत्यव धनुस्त्वं प्रभुं सहस्राक्ष सहस्राक्षशतेषु दे सहस्राक्षेति सहस्र अक्ष शतेषु दयिति शत इषु दे निशीर्य शल्यानाम् निशीर्येति निशीर्य शल्यानाम् मुखा मुखा शिवः शिवो नः न सुमनाः सुमना भव सुमना इति सुमनाः भवेति भव विज्यं धनुः विज्यमिति वीज्यम् धनुः कपर्दिनः कपर्दिनो विशल्यः
कपर्दिनो विशल्यः विशल्यो बाणवान् विशल्यो बाणवान् विशल्यो बाणवान् विशल्य इति विशल्यः विशल्य इति विशल्यः विशल्य इति विशल्यः बाणवागम् उत बाणवागुम् उत बाणवागुम् उत बाणवानिति बाणवान् बाणवानिति बाणवान् बाणवानिति बाणवान् उतेत्युत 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 अनेशन्नस्य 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 अस्येशवः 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 इशव आबुः इशव आबुः इशव आबुः आबुरस्य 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 अस्य दिशं गतिः अस्य निषङ्गतिः अस्य निषङ्गतिः निषङ्गतिरिति निषङ्गतिः निषङ्गतिरिति निषङ्गतिः निषङ्गतिरिति निषङ्गतिः याते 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 ते हेतिः हेतिर्मीडुष्टम हेतिर्मेदुष्टम हेतिर्मेदुष्टम मीडुष्टमहस्ति मेडुष्टमस्ते मेडुष्टमस्ते मीडुष्टमेति मीडुः तम मेडुष्टमेति मेडुः तम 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 मीडुष्टमेति मीडुः तम मेडुष्टमेति मेडुः तम मेडुष्टमेति मेडुः तम हस्ते बभूव हस्ते बभूव हस्ते बभूव बभूवते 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 ते धनुः ते धनुः ते धनुः धनुरिति धनुः धनुरिति धनुः धनुरिति धनुः तयास्मान् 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 अस्मान् विश्वतः अस्मान् विश्वतः अस्मान् विश्वतः विश्वतस्त्वं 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 त्वमयक्ष्मया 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 अयक्ष्मया परि अयक्ष्मया परि अयक्ष्मया परि परिभुज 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 भुजेति भुज भुजेति भुज भुजेति भुज नमस्ते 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 ते अस्तु ते अस्तु ते अस्तु अस्त्वायुधाय अस्वायुधाय अस्वायुधाय आयुधाय नातताय आयुधाय नातताय आयुधाय नातताय अनातताय धृष्णवे अनातताय धृष्णवे अनातताय धृष्णवे अनाततायेत्यना तताय अनाततायेत्यना तताय अनाततायेत्यना तताय अनाततायेत्यना तताय अनाततायेत्यना
धृष्णव इति धृष्णवे धृष्णव इति धृष्णवे धृष्णव इति धृष्णवे उभाभ्यामुत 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 उत ते उतते उतते ते नमः ते नमः ते नमः नमो बाहुभ्याम् नमो बाहुभ्याम् नमो बाहुभ्याम् बाहुभ्यां तव बाहुभ्याम् तव बाहुभ्याम् तव बाहुभ्यामिति बाहुभ्याम् बाहुभ्यामिति बाहुभ्याम् बाहुभ्यामिति बाहुभ्याम् तव धन्वने तव धन्वने तव धन्वने धन्वन इति धन्वने धन्वन इति धन्वने धन्वन इति धन्वने परिते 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 ते धन्वनः ते धन्वनः ते धन्वनः धन्वनो हीतिः धन्वनो हेति धन्वनो हेति हेतिरस्मान् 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 अस्मान् वृणक्तो अस्मान् वृणक्तो अस्मान् वृणक्तो वृणक्तु विश्वतः वृणक्तो विश्वतः वृणक्तो विश्वतः विश्वत इति विश्वतः विश्वत इति विश्वतः विश्वत इति विश्वतः अतो यः अतो यः अतो यः अतो इत्यतो अतो इत्यतो अतो इत्यतो इषुधिः यैषुधिः यैषुधिः इषुधिस्तव ईशुधिस्तव ईशुधिस्तव इषुधिरिति इषुधिः ईशुधिरीशो दिः ईशुधिरीशो दिः तवारे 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 हरे अस्मत् आरे अस्मत् आरे अस्मत् अस्मन्नि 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 निदेहि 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 देहितं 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 तमिथितं तमिथितं